लीलालब्धस्थापितलुप्ताखिललोका लोकातीतैर्योगिभिरन्तश्चिरमृग्या बालादित्यश्रेणिसमानद्युतिपुञ्जा गौरीमम्बा मम्बुरुहाक्षी महबीडे प्रत्याहारध्यानसमाधिस्थितिभाजा नित्यं चित्ते निर्वृतिकाष्ठां कालयन्ती सत्यज्ञानानन्दमयीं तां तनुरूपा गौरीमम्बा मम्बुरुहाक्षी महमेडे। चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालङ्कृतनीलालकभारा इन्द्रोपीन्द्रार्द्यार्चितपादाम्बुजयुग्मा गौरीमम्बा मम्बुरुहाक्षी महमीडी आदिक्षान्तमक्षरमूर्त्या विलसन्ती भूते भूते भूतकदम्बप्रसवित्री शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बा मम्बुरुहाक्षी महमीडे मूलाधारादुत्थितविध्याविधिरन्ध्रं शौरं चान्द्रं व्याप्य विहारज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्थां सुखरूपा गौरीमम्बा मम्बुरुहाक्षी महमीडे नित्यशुद्धो एको जगदीशा साक्षी अस्य सर्वविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीमम्बा मम्बुरुहाक्षी महमीडी यस्या कुक्षौलीनमखण्डं जगदण्डं भूयो भूयः प्रादुर्भूदुत्थित वा पत्या सार्धं ताम्रजताद्रौ विहरन्ती गौरीमम्बा मम्बुरुहाक्षी महमीडे यस्यामूतं प्रोतमशेषं मणिमाला सूत्रे यद्वत्कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीया गौरीमम्बा मम्बुरुहाक्षी महमीडे नानाकारै शक्तिकदम्बैर्भुवनानि व्याश्यस्त्वैरं क्रीडति येयं स्वयमेका कल्याणी तां कल्पलतामानति भाजा गौरीमम्बामं महमीडी आशापाशक्लेशविनाशं विदधानां पादां भोज ध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बा मम्बुरुहाक्षी महमीडी प्रातःकाले भावविशुद्ध प्रणिधाना भक्त्या नित्यम् जल्पति गौरी दशकम्या वाचां सिद्धिं सम्पदमग्र्यां शिवभक्ती तस्यावश्यं पर्वतपुत्री विदधाति लीलालब्धस्थापितलुप्ताखिललोका लोकातीतैर्योगिभिरन्तश्चिरमृग्या बालादित्यश्रेणिसमानद्युतिपुञ्जा गौरीमम्बा मम्बुरुहाक्षी महबीडे ्याहारध्यानसमाधिस्थितिभाजा नित्यं चित्ते निर्वृतिकाष्ठां कलयन्ती सत्यज्ञानानन्दमयीं तां तनुरूपा गौरीमम्बा मम्बुरुहाक्षी महमेडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालङ्कृतनीलालकभारा इन्द्रोपेन्द्रार्द्यार्चितपादाम्बुजयुग्मा गौरीमम्बा मम्बुरुहाक्षी महमीडी आदिक्षान्तमक्षरमूर्त्या विलसन्ती भूते भूते भूतकदम्बप्रसवित्री शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरी मम्बा मम्बुरुहाक्षी महमीडे मूलाधारादुत्थितवीद्याविधिरन्ध्रं शौरं चान्द्रं व्याप्य विहारज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्थां सुखरूपा गौरीमम्बा मम्बुरुहाक्षी महमीडे नित्यशुद्धो एको जगदीशा साक्षी यस्य सर्वविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीमम्बा मम्बुरुहाक्षी महमीडी यस्या कुक्षौलीनमखण्डं जगदण्डं भूयो भूयः प्रादुर्भूदुत्थितवा पत्या सार्धं ताम्रजताद्रौ विहरन्ती गौरीमम्बा मम्बुरुहाक्षी महमीडे यस्यामूतं प्रोतमशेषं मणिमाला सूत्रे यद्वत्कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीया गौरीमम्बा मम्बुरुहाक्षी महमीडे नानाकारैः शक्तिकदम्बैर्भुवनानि व्याश्यस्त्वैरं क्रीडति येयं स्वयमेका कल्याणी तां कल्पलतामानति भाजा गौरीमम्बामं महमीडी आशापाशक्लेशविनाशं विदधानां पादां भोज ध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बा मम्बुरुहाक्षी महमीडी प्रातःकाले भावविशुद्ध प्रणिधाना भक्त्या नित्यम् जल्पति गौरी दशकम्य वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति लीलालब्धस्थापितलुप्ताखिललोका लोकातीतैर्योगिभिरन्तश्चिरमृग्या बालादित्यश्रेणिसमानद्युतिपुञ्जा गौरीमम्बा मम्बुरुहाक्षी महबीडे ्याहार नित्यं चित्ते निर्वृतिकाष्ठां कलयन्ती सत्यज्ञानानन्दमयीं तां तनुरूपा गौरीमम्बा मम्बुरुहाक्षी महमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालङ्कृतनीलालकभारा इन्द्रोपेन्द्रार्द्यार्चितपादाम्बुजयुग्मा गौरीमम्बा मम्बुरुहाक्षी महमीडी दिक्षान्तमक्षरमूर्त्या विलसन्ती भूते भूते भूतकदम्बप्रसवित्री शब्दब्रह्मानन्दमयीं तां तटिदाभा गौरी मम्बा मम्बुरुहाक्षी महमीडे मूलाधारादुत्थितविध्याविधिरन्ध्रं शौरं चान्द्रं व्याप्य विहारज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्थां सुखरूपा गौरीमम्बा मम्बा मम्बुरुहाक्षी महमेडे नित्यशुद्धो एको जगदीशा साक्षी यस्य सर्वविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीमम्बा मम्बुरुहाक्षी महमीडी यस्या कुक्षौलीनमखण्डं जगदण्डं भूयो भूयः प्रादुर्भूदुत्थित वा पत्या सार्धं ताम्रजताद्रौ विहरन्ती गौरीमम्बा मम्बुरुहाक्षी महमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत्कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीया गौरीमम्बा मम्बुरुहाक्षी महमीडे नानाकारैशक्तिकदम्बैर्भुवनानि व्याश्यस्त्वैरं क्रीडति येयं स्वयमेका कल्याणी तां कल्पलतामानति भाजा गौरीमम्बामम्बुरुहाक्षी महमीडी आशापाशक्लेशविनाशं विदधानां पादां भोज ध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बा मम्बुरुहाक्षी महमीडी काले भावविशुद्ध प्रणिधाना भक्त्या नित्यं गौरी दशकम्य वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति लीलालब्धस्थापितलुप्ताखिललोका लोकातीतैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानद्युतिपुञ्जा गौरीमम्बा मम्बुरुहाक्षी महबीडे ्याहार नित्यं चित्ते निर्वृतिकाष्ठां कलयन्ती सत्यज्ञानानन्दमयी तां तनुरूपा गौरीमम्बा मम्बुरुहाक्षी महमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालङ्कृतनीलालकभारा इन्द्रोपेन्द्रार्द्यार्चितपादाम्बुजयुग्मा गौरीमम्बा मम्बुरुहाक्षी महमीडी आदिक्षान्तमक्षरमूर्त्या विलसन्ती भूते भूते भूतकदम्बप्रसवित्री शब्दब्रह्मानन्दमयीं तां तटिदाभा गौरीमम्बा मम्बुरुहाक्षी महमीडे मूलाधारादुत्थितविध्याविधिरन्ध्रं शौरं चान्द्रं व्याप्य विहारज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्थां सुखरूपा गौरी मम्बुरुहाक्षी महमीडे नित्यशुद्धो एको जगदीशा साक्षी अस्य सर्वविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीमम्बा मम्बुरुहाक्षी महमीडी यस्या कुक्षौलीनमखण्डं जगदण्डं भूयो भूयः प्रादुर्भूदुत्थित वा पत्या सार्धं ताम्रजताद्रौ विहरन्ती गौरीमम्बा मम्बुरुहाक्षी महमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत्कापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीया गौरीमम्बा मम्बुरुहाक्षी महमीडे नानाकारैः शक्तिकदम्बैर्भुवनानि व्याश्यस्त्वैरं क्रीडति येयं स्वयमेका कल्याणी तां कल्पलतामानति भाजा गौरीमम्बामम्बुरुहाक्षी महमीडी आशापाशक्लेशविनाशं विदधानां पादां भोज ध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बा मम्बुरुहाक्षी महमीडी प्रातःकाले भावविशुद्ध प्रणिधाना भक्त्या नित्यं जल्पति गौरी दशकम्य वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति इति श्रीशङ्कराचार्यकृत गौरीदशकं सम्पूर्णम्